अस्तु, सर्वेभ्यः नमस्काराः। नमस्कारः। शुभ मध्याह्नः। इदानीं प्रारम्भं कुर्मः। शुभ मध्याह्न भगिनी। पठत संस्कृतं, वदत संस्कृतं, लसतु संस्कृतं चिरं गृहे गृहे च पुनरपि, गृहे गृहे च पुनरपि। ज्ञानवैभवं वेदवाङ्मयं लसति यत्र भवभयापहारिमुनिभिरार्जितं, कीर्तिरार्जिता यस्य प्रणयनात् व्यासभासकालिदासबाणमुख्यकविभिः। पठत संस्कृतं, वदत संस्कृतं, लसत संस्कृतं चिरं गृहे गृहे च पुनरपि। स्थानमूर्जितं यस्य मन्वते वाग्विचिन्तका हि वाक्षु यस्य वीक्ष्य मधुरतां, यद्विना जना नैव जानते भारतीय संस्कृतिं सनातनाभिधाम्बरम्। पठत संस्कृतं, लसत संस्कृतं, वदत संस्कृतं चिरं गृहे च पुनरपि। जयतु संस्कृतं संस्कृतिस्तथा संस्कृतस्य संस्कृतेश्च प्रणयनाच मनुकुलं। जयतु संस्कृतं जयतु मनुकुलं, जयतु जयतु संस्कृतं, जयतु जयतु मनुकुलम्। सर्वेभ्यः नमस्काराः। इदानीं पुनस्मरणं कुर्मः। दिनत्रयम् अभवत् किल, सर्वे विस्मृतवन्तः वा किं पठितवन्तः इति? स्मरन्ति वा सर्वे? स्मरन्ति वा? स्वल्पं स्वल्पं स्मरामि। स्मरन्ति वा? उत्तमम्। अस्तु, वयं नूतनतया किं पठितवन्तः? भविष्यत्कालः पठितवन्तः। अहम् अद्य पठामि, ह्यः पठितवती, श्वः पठिष्यामि। अद्य पिबामि, ह्यः पीतवती, श्वः पास्यामि। अनन्तरम् इदानीम् अहं भोजनं खादामि, अनन्तरं निद्रामि इति अस्ति। तर्हि अहं खादित्वा निद्रामि, अहं दन्तधावनं कृत्वा दुग्धं पिबामि, अहं क्रीडित्वा दूरदर्शनं पश्यामि, दूरदर्शनं पश्यामि। अनन्तरं यदा यदा भवान् आगच्छति तदा एव वयं पठामः। अनन्तरं वयं रुचयः अपि ज्ञातवन्तः। आम्ल, कटु, तिक्त, लवण, कषाय, आम्ल, कटु, तिक्त, लवण, कषाय, इतोपि किमस्ति? मधुरं। मधुरम्, उत्तमं, मधुरम्। अनन्तरं वर्णाः, काषायवर्णः, श्वेतवर्णः, नीलवर्णः, कृष्णवर्णः, पीतवर्णः, पाटलवर्णः, पाटलवर्णः, एतादृशम्। What is पाटलवर्णः? नोबलेन पाटलवर्णं लघुबालिकाः बहु इच्छन्ति। किमस्ति तत्? पाटलवर्णः, पिङ्क्। अस्तु, इतोपि वयम् अद्यतनवार्तापत्रिका, ह्यस्तनवार्तापत्रिका, श्वस्तनवार्तापत्रिका इति पठितवन्तः। अनन्तरं बालकः अद्य गच्छति, बालकः ह्यः गच्छति स्म इति।
इदानीं महिला अस्मि, पूर्वम् अहं बालिका आसम्, आसम् अस्मि, आसम् अस्मि। अस्तु, अनन्तरम् अभवत्, 14,200 वर्षे मोदी प्रधानमन्त्री अभवत्। अस्तु, अनन्तरम् अग्रे गच्छामः वा? अस्तु, भोजनं कृत्वा ताम्बूलं खादति, उत्तमम्। अनन्तरम् इतोपि अग्रे गच्छामः। इदानीं वयं सम्बन्धः विषये अपि दृष्टवन्तः। इदानीं वयं प्रेजेंट मोड मध्ये गच्छति वा? अस्तु, इदानीं पश्यन्तु, पुरातनं गृहं, पुरातनं गृहं, पुरातनं गृहं, नूतनं गृहं, नूतनं गृहं, पुरातनं गृहं, नूतनं गृहं, पुरातनं गृहं, नूतनं गृहं, पुरातनं देवालयं, पुरातनदेवालयः, नूतनदेवालयः, पुरातनदेवालयः, नूतनदेवालयः, पुरातनगृहं, नूतनगृहम्। अस्तु, बहु पूर्वं गच्छतु, पूर्वं गच्छतु। बहु जलमस्ति, अत्र बहु जलमस्ति, अत्र किञ्चित् जलमस्ति, अत्र बहु जलमस्ति, अत्र किञ्चित् जलमस्ति। कुम्भकर्णः बहु खादति, रामः किञ्चित् खादति। कुम्भकर्णः बहु खादति, रामः किञ्चित् खादति। दीर्घः पन्थानः, ह्रस्वः पन्थानः, दीर्घः पन्थानः, ह्रस्वः पन्थानः। पन्थानः इत्युक्ते मार्गः, दीर्घः मार्गः, ह्रस्वः मार्गः। अत्र दीर्घ भित्तिः, ह्रस्व भित्तिः, दीर्घ भित्तिः, ह्रस्व भित्तिः। उन्नतः पुरुषः, वामनः पुरुषः, उन्नतः पुरुषः। भगिनी दर्शयितुं शक्नोति वा पॉइंटर्? आमां, उन्नतः पुरुषः, वामनः पुरुषः। नारिकेलवृक्षः कथमस्ति? उन्नतः अस्ति। नारिकेलवृक्षः उन्नतः अस्ति। तुलसीवृक्षः वामनः अस्ति। उन्नतः पुरुषः, वामनः पुरुषः। अत्रापि उन्नत महिला, वामन पुरुषः, उन्नत महिला, वामन पुरुषः। अत्र गणेशः स्थूलः, कार्तिकेयः कृशः। अनन्तरं स्थूल, स्थूलः पुरुषः, कृशः पुरुषः, स्थूलः पुरुषः, कृशः पुरुषः, स्थूलः कृशः। इदानीं वयं किं किं जानीमः? पुरातनभवनं, नूतनभवनं। कुम्भकर्णः बहु खादति, रामः किञ्चित् खादति। दीर्घः मार्गः, ह्रस्वः मार्गः। उन्नतः पुरुषः, वामनः पुरुषः। स्थूलः पुरुषः, कृशः पुरुषः।
अनन्तरं दीर्घपन्तः दीर्घपन्तः दीर्घमार्गः इति स्वीकरोतु। पन्थानः किञ्चित् एतत् क्लिष्टकरं भवति चेत् मार्गः, दीर्घः मार्गः, ह्रस्वः मार्गः। अस्तु, मृगाः हरिणः गर्दभः अश्वः सिंहः गजः उष्ट्रः तक्रः क्षमतां नक्रः। मध्याह्नभोजनसमयः खलु, अतः तक्रम् इत्युक्ते किं? बटर् मिल्क्। अस्तु, नक्रः व्याघ्रः मार्जारः चिक्रोडः वृकः शृगालः मूषिकः शुनकः भेकः शशकः सर्पः धेनुः वानरः अजः चित्रोष्ट्रः। गुजरात राज्ये अक्षरधाम अस्ति। तादृश अक्षरधाम देहल्यामपि अस्ति। तादृश मम समीपे तादृश संध्या भगिनी, भवत्याः समीपे पत्रं वा लेखनी वा अस्ति वा? दर्शयतु, किमपि अस्ति चेत् दर्शयतु। अङ्कनी अस्ति। अस्तु, तादृश अङ्कनी मम समीपे नास्ति। तादृश अङ्कनी मम समीपे नास्ति। भवत्याः समीपे एतादृश अङ्कनी अस्ति वा, लेखनी अस्ति वा? एतादृश लेखनी भवत्याः समीपे अस्ति वा? तादृश लेखनी न अस्ति। एतादृश लेखनी भवत्याः समीपे अस्ति वा? न अस्ति। तादृशं लेखनी न अस्ति। भवती प्रश्नं पृच्छतु। एतादृशं पुस्तकम् अस्ति वा भवती समीपे? मम समीपे तादृश पुस्तकं नास्ति। मम समीपे इदानीं तादृश पुस्तकं नास्ति। तादृश एतादृश कीदृश पुस्तकम् अस्ति भवत्याः समीपे? कीदृश पुस्तकम् अस्ति भवत्याः समीपे? मम समीपे एतादृशं पुस्तकम् अस्ति। उत्तमम् उत्तमम्, अवगतं किल? तादृश एतादृश कीदृश। देहल्यां गुजरात अक्षरधाम सदृशम् अक्षरधाम अस्ति। सदृशं देहल्यां गुजरात अक्षरधाम सदृशं अक्षरधाम अस्ति। सदृशं एतादृश प्रतिमा अन्यत्र नास्ति। एतादृश पुण्यस्थलं नास्ति। शिवाजी सिंहसदृशः आसीत्। सिंहसदृशः। शकुन्तला देवी संगणकसादृशी आसीत्। रमेशस्य गृहे द्वारद्वययुक्तं शीतकम् अस्ति। अर्जुनस्य अक्षयं तूणीरम् आसीत्। अमितशाह महोदयस्य विशिष्टं कौशलम् आसीत्। कौशलम्। इदानीं वयं अस्माकं अवयवानां नामानि जानीमः। अवयवानां नामानि जानीमः। अत्र पश्यन्तु, शीर्षकं शीर्षम् अथवा शीर्षकं द्वयोरपि समानं। केशाः बहवः अस्ति चेत् केशाः, एकमेव अस्ति चेत् केशः।
बहवः अस्ति चेत् केशाः। कपोलः कपोलः कपोलः। चिबुकं चिबुकं चिबुकं। भ्रूः भ्रूः। नेत्रं नेत्रं। कर्णः कर्णः। नासिका नासिका। मुखं मुखं मुखं। एतत् वदनम् एतत् मुखं मुखं वदनम्। ओष्ठः ओष्ठः ओष्ठौ। द्वयोः मिलित्वा ओष्ठौ। एकः ओष्ठः। दन्ताः दन्ताः। जिह्वा जिह्वा। कण्ठः कण्ठः कण्ठः। ग्रीवा एतद् ग्रीवा। कण्ठः ग्रीवा। स्कन्धः स्कन्धः स्कन्धः। प्रगाढः क्षम्यतां प्रगण्डः प्रगण्डः। कूर्परः प्रकोष्ठः प्रकोष्ठः। प्रकोष्ठः इत्युक्ते द्वयम् अस्ति, अर्थद्वयम् अस्ति। एकमस्ति एतत् प्रकोष्ठः, वयं यत्र स्मः तदपि प्रकोष्ठः। अस्तु अग्रे। बाहुः बाहुः। मणिबन्धः मणिबन्धः। हस्तः हस्तः। अंगुलिः अंगुलिः। नखः नखः। वक्षस्थलं वक्षस्थलं। उदरम् उदरम्। नाभिः नाभिः। कटिः कटिः। ऊरुः ऊरुः। जानुः जानुः। जंघा जंघा। पादः पादः। इदानीम् अवगतं किल? अग्रे गच्छामः। इदानीं पर्यन्तं वयम् एतत् त्वा इति जानीमः। त्वा इत्युक्ते किम्? अहं गच्छामि, अहं विद्यालयं गच्छामि, अहं पठामि, अहं विद्यालयं गत्वा किमर्थं विद्यालयं गच्छति? पठनार्थम् अथवा पठितुम्। अहं पठितुं विद्यालयं गच्छामि। अहं शेर् करोति वा भगिनी? अहं पठितुं विद्यालयं गच्छामि। अहं चलनचित्रं द्रष्टुं चित्रशालां गच्छामि। अहं पाकं कर्तुं पाकशालां गच्छामि। वृद्धः पठितुम् उपनेत्रं धरति। युवकः कार्यालयं गन्तुं
यानस्य आरक्षणं करोति। अत्र गच्छति गन्तुं, पतति पतितुं, क्रीडति क्रीडितुं, हसति हसितुं, खादति खादितुं, वदति वक्तुं, पिबति पातुं, नयति नेतुं, पश्यति द्रष्टुं, पृच्छति प्रष्टुं, आगच्छति आगन्तुं, पश्यति द्रष्टुं, पृच्छति प्रष्टुं, त्यजति त्यक्तुं, जानाति ज्ञातुं, करोति कर्तुं, ददाति दातुं, स्मरति स्मर्तुं, शृणोति श्रोतुं, उत्तिष्ठति उत्थातुं, उपविशति उपवेष्टुं, स्थापयति स्थापयितुम्। इदानीम् उदाहरणानि कानिचन अहं वदामि, सर्वे अपि प्रयत्नं कुर्वन्ति वा? अस्तु। अहं संस्कृतं ज्ञातुं कक्षायाम् अस्मि। अहं श्रोतुं संगीतशालां गच्छामि। अहं स्मर्तुम् अहं पूर्वज्ञापकानि स्मर्तुं चित्राणि उद्घाटयामि। पूर्वतन चित्रं भवति किल, चित्राणि उद्घाटयामि। अहम् उपवेष्टुम् आसन्दं स्वीकरोमि। इदानीं कः वदति, का वदति? अद्य बहु नूतना बहवः न सन्ति एव, किमर्थम्? अस्तु, चिन्ता नास्ति। ये सन्ति ते कृपया वदन्तु। अहं संस्कृतं ज्ञातुं पठामि। उत्तमम् उत्तमं, भ्रमरा महोदये। अन्य केऽपि सन्ति वा? अहं वदामि वा? वदतु तत् महोदय। अहं गातुं द्वारं पिदधामि। उत्तमम् उत्तमम्। गर्दभः आगच्छति इति शङ्कया। यदि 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 गर्दभः आगच्छति अहम् अपि गानं वक्तुम् इच्छामि। ओ उत्तमम्। गातुम् इच्छामि, गातुम् इच्छामि। अहं गीतं रचयितुं लेखनीं स्वीकरोमि। उत्तमं, बहु उत्तमं दीपा महोदय। अहम् उत्थातुं कार्यालये गच्छामि। अहं कार्यालयं गन्तुम् उत्थामि। गन्तुम् उत्थामि। Okay. Why can't we use the other way? उत्तिष्ठामि। उत्तिष्ठामि। अहं कार्यालयं गन्तुम् उत्तिष्ठामि। Why can't I use अहम् उत्थातुं कार्यालये गच्छामि? इत्युक्ते भवती कार्यालयं किमर्थं गच्छति इत्युक्ते उत्थातुं गच्छति वा? It becomes I am going to the office to get up. Okay. Okay. Kriya, where Kriya is there, I can use second one. Agantum, utthatum. Okay. यदा भवती अहम् आगन्तुं कार्यालये गच्छामि। अहम् आगन्तुं नास्ति, अहं कार्यं कर्तुं कार्यालयं गच्छामि। कार्यं कर्तुं कार्यालयं गच्छामि। भगिनी अहं स्वपितुं कार्यालयं गच्छामि। अस्तु। अहं देवम् अर्चितुं देवालयं गच्छामि। उत्तमं, देवम् अर्चितुं देवालयं गच्छामि। अस्तु। अहं प्रसादं स्वीकर्तुं मन्दिरं गच्छामि। उत्तमम् उत्तमम्। अस्तु, अहमपि। अस्तु। बालकाः क्रीडितुं
क्रीडाङ्गणं गच्छन्ति उत्तमम् बालकाः क्रीडितुं क्रीडाङ्गणं गच्छन्ति उत्तमम् अन्य केपि अस्ति वा गणेश भट्ट महोदय भागवत महोदय अहं वदामि वदतु महोदय बालकः पठन्तु पाठशाला गच्छति उत्तमं बालकः पठितुं पाठशालां गच्छति उत्तमम् अहं क्रीडितुं क्रीडालयं गच्छामि उत्तमं क्रीडाङ्गणं गच्छामि अस्तु अन्ये गीता महोदये गीता हनुमान् महोदये मेहा महोदये पूजा कर्तुं पूजालये देवालयं गच्छामि उत्तमं पूजां कर्तुं देवालयं गच्छामि उत्तमम् अहं जलं पातुं कूपे गच्छामि अहं जलं पातुं पाकशालायां गच्छति वा No, she goes to a well. Coupe. नहीं कूपस्य समीपं गच्छति वा कूपे गच्छामि इत्युक्ते कूपस्य अन्तः गच्छति वा न किल अतः एव कूपस्य समीपं गच्छामि अहं खग नेतुं सरोवरे गच्छामि उत्तमं सरोवरं गच्छामि अहं वार्ताः प्रष्टुं श्रोतुं दूरदर्शन पश्यति अहं वार्तान् श्रोतुम् अथवा वार्ता श्रोतुं दूरदर्शनं पश्यामि बहु उत्तमम् अन्ये केपि अवशिष्टाः सन्ति वा निवास महोदया शोभिता महोदये अहं खादितुं पाकशालां गच्छामि उत्तमम् अहं खादितुं पाकं करोमि खादनार्थमेव करोति किल उत्तमम् उमा महोदये अस्तु चिन्ता नास्ति अहं विद्यालयं गच्छामि अहं फलानि खादितुं सन्यासाश्रमं स्वीकरोमि उत्तमं विना सन्यासं स्वीकृत्य अपि फलं खादितुं शक्नोति वा भवान् ज्ञानफलम् इच्छति एव उत्तमम् अस्तु अग्रे गच्छामः वा वयं सर्वे संस्कृते वक्तुं दशदिनशिबिरम् आगच्छामः संस्कृतेनैव वक्तुं दशदिनशिबिरम् आगच्छामः बहु उत्तमम् अग्रे सन्ध्या भगिनी बहिः गन्तुम् इच्छामि किन्तु गृहबन्धनम् अस्ति रावणः शक्तिशाली किन्तु दुर्जनः मधुरपाकं कर्तुम् इच्छति किन्तु शर्करा नास्ति पुत्रः बुद्धिमान् अस्ति किन्तु न पठति पाण्डवानां सेना न्यूना अस्ति किन्तु कृष्णस्य अनुग्रहः आसीत् इति जयः अभवत् किन्तु अहं बहिः गन्तुम् इच्छामि किन्तु वृष्टिः अस्ति अवगतं किन्तु किन्तु इति किन्तु अवगतं वा किन्तु इति कोऽपि एकं वाक्यं वदति वा बहिः गन्तुम् इच्छामि किन्तु गृहबन्धनम् अस्ति चेत्
I'm just using the अस्तु अस्तु मुखकवचं गृहबन्धनम् इत्युक्ते तद् नास्ति, लाक्डौन् अस्ति, तस्मिन् समये कोऽपि बहिः न गच्छति किल, तस्मिन् समये तदस्ति गृहबन्धनम्। अस्तु उत्तमं। बहिः गन्तुम् इच्छामि किन्तु वृष्टिः भवति। मुख आच्छादनं नास्ति। मुख आच्छादनं ओके। बहिः गन्तुम् इच्छामि किन्तु मुख आस्वादनं आच्छादनं नास्ति। मुख मास्क नो police what you call police आरक्षकः। बहिः गच्छुम् इच्छामि किन्तु आरक्षः don't allow means ताडयति is punishing but not allowing means अस्मान् अनुमति न ददाति। किन्तु आरक्षः अस्मान् अनुमति न ददामि नदाति। हाँ करेक्ट आरक्षकः अत्र आरक्षकी अनुमतिं न ददाति। अस्तु अग्रे गच्छामः वा? ललिता बहु सुन्दरी अस्ति किन्तु कार्यं न करोति। उत्तमं, बहु उत्तमम्। इदानीम् अहम् आह्वयामि, सर्वे मम गृहम् आगच्छन्तु, सन्ध्या भगिनी मम गृहम् आगच्छन्तु इति अहं वदामि। सा मम समीपे एव निवसति, तर्हि सा किं वदति, अहं निश्चयेन आगच्छामि। अद्य पाकं करोति वा सन्ध्या भगिनी? निश्चयेन अहं करोमि। अद्य उपायम् अस्ति वा? नास्ति खलु। भवती निद्रां करोति वा अद्य? निश्चयेन करोमि, प्रतिदिनं करोमि। अस्तु उत्तमम्। अद्य 9 वादने निश्चयेन दीपं ज्वालयामि। निश्चयेन दीपं ज्वालयामि। अस्तु निश्चयेन इति। सर्वे अहं निश्चयेन पूजां करोमि। उत्तमम् उत्तमम्। इदानीं सर्वे पठितवन्तः वा? 1 तः 50 पर्यन्तम्। अस्तु इदानीं किं कुर्मः, अहं किं संख्याः ददामि, कृपया स्मरन्तु संख्याः। भ्रमरा महोदये 1, भवत्याः संख्या 1, भागवत महोदये भवतः संख्या 2, दत्तु महोदय 3, दीपा महोदये 4, गणेश भट्ट महोदयः 5, गीता आर महोदये 6, गीता हनुमान महोदये 7, हीमा महोदये 8, मेहा महोदये 9, श्रीधर महोदये 10, निवास महोदये 11, सनंदम महोदय 12, शांति भगिनी अस्तु सत्यावती भगिनी 12 पर्यन्तम् अभवत् किल, 13, शोभिता महोदये 14, सुधा महोदये 15, उमा महोदये 16। अस्तु इदानीं स्मरन्ति किल सर्वे? इदानीं भ्रमरा महोदये प्रारम्भं करोतु कृपया। 1 इति वदतु। 1 दृष्ट्वा वदति चेदपि सम्यक् एव। 1 उत्तमम्। अनन्तरं झटिति वदन्तु सर्वे। भागवत महोदय 2, 2, 3, 4, 5, उत्तमम्। 7, 7,
अष्ट अष्ट का अस्ति कः अस्ति अष्ट अस्तु नव नव कः अस्ति नव दशमं दश दश एकादश एकादश सावित्री महोदय दश भवत्याः दश वा अस्तु सत्यवती महोदय भवती एकादश इति वदतु द्वादश द्वादश मम मम द्वादश न आनन्दं द्वादश अस्तु अनन्तरं त्रयोदश सुधा महोदय पञ्चदश अस्तु चिन्ता नास्ति यः कोऽपि वदतु इदानीं अहं वदामि वा 1 2 3 4 अस्तु वदतु यदा पञ्च आगच्छति अस्तु अहमेव एतादृशं कुर्मः तर्हि अहं भवती 1 2 3 4 5 मा वदतु ओम् ओके 6 7 8 9 ओम् तादृशं वदतु 20 पर्यन्तं शीघ्रं वदतु सॉफ्ट स्किल्स 1 2 3 4 ओम् 6 7 8 9 ओम् 11 12 13 14 ओम् 16 17 18 19 ओम् उत्तमं बहु उत्तमम् इदानीं दत्तु महोदय भवान् 1 2 ओम् 4 5 ओम् तादृशं 10 पर्यन्तं वदतु आचार्ये बालकः अस्मि प्रयत्नं करोतु अस्तु चिन्ता नास्ति भगवत् महोदय भवान् प्रयत्नं करोति वा भगवत् महोदय अहं करोमि अस्तु करोतु अहं प्रयत्नं करोमि ओके अस्तु भ्रमर महोदय वदतु गणेश भट्ट महोदय गणेश भट्ट महोदय अहं पुनः भवतः समीपे आगच्छामि प्रथमं भ्रमर महोदय 1 2 ओम् 4 5 ओम् 7 8 ओम् 10 11 ओम् 13 14 ओम् 16 17 ओम् 18 19 ओम् 18 नास्ति ओम् 19 20 okay alternate to the third number third number of 3 kila I took every third number ohm सम्यक् एव उक्तवती 16 पर्यन्तं सप्तमे 15 पर्यन्तं सम्यक् एव उक्तवती अनन्तरं किञ्चित् 16 17 ओम् अनन्तरं 19 भवती 18 19 इति उक्तवती ओके उत्तमं गणेश भट्ट चिन्ता नास्ति गणेश भट्ट महोदय भवान् मल्टिपल्स ऑफ 4 ओके 1 2 3 ओम् 1 2 3 ओम् 5 6 7 ओम् ओम् 9 10 11 ओम् 13 14 15 ओम् उत्तमं 17 18 19 20 ओम् उत्तमम् उत्तमम् उत्तमः प्रयत्नः श्वः अपि अहम् एतादृशं पृच्छामि कृपया सर्वे वदन्तु इदानीं सन्ध्या भगिनी अग्रे गच्छामः वा अस्तु इदानीं वयं संस्कृतं पठितवन्तः अथवा पठामः किल इदानीं वयं संस्कृतं पठामः किल सन्ध्या भगिनी आमाम् एकनिमिषम् इदानीं विशेषणपदमस्ति अस्तु तद् दर्शयतु चिन्ता नास्ति आमाम् भवत्याः नाम सन्ध्या किल आम्
मम नाम सन्ध्या। भ्रमरा भगिनी, भवत्याः नाम भ्रमरा भगिनी किल? मम नाम भ्रमरा एव। उत्तमं। किल वा इति। अस्तु, चिन्ता नास्ति। प्रथममेव दर्शयतु भगिनी। उत्तमः बालकः, उत्तमः बालकः, उत्तमा बालिका, उत्तमं पुस्तकम्। चतुरः बालकः, चतुरा बालिका, चतुरं पुस्तकम्। स्थूलः बालकः, स्थूला बालिका, स्थूलं पुस्तकम्। समीचीनः बालकः, समीचीना बालिका, समीचीनं पुस्तकम्। वीरः बालकः, वीरा बालिका, वीरं पुस्तकम् इति मास्तु। अस्तु, तादृशम् इदानीं किम् अभ्यासार्थं स्वीकर्तुं शक्नुमः। समर्थः बालकः, समर्था बालिका, समर्थं यानं। पुस्तकमेव सदा न आवश्यकम्। सरलं पुस्तकं, सरलः प्रश्नः, सरला परीक्षा। इदानीं कोऽपि प्रयत्नं करोति वा? सुन्दरः पुरुषः रामः, सुन्दरा स्त्री सीता, सुन्दरं पुस्तकं रामायणम्। उत्तमं, बहु उत्तमं। सुन्दरः सुन्दरी आगच्छति, सुन्दरी सुन्दरं। बहु उत्तमं, बहु उत्तमं भ्रमरा महोदय। अग्रिमम् अहं प्रयत्नं करोमि। करोतु करोतु महोदय। उत्तमः रामः, उत्तमा सीता, उत्तमं पुस्तकम्। उत्तमं, बहु उत्तमम्। अत्रापि केचन सन्ति किल, तदपि स्वीकर्तुं शक्नुमः। उत्तमं लड्डुकं, मधुरं लड्डुकं, मधुरं लड्डुकं। उन्नता उत्पीठिका, उत्तमम्, उन्नता उत्पीठिका। सुन्दरं पुष्पं, सुन्दरं पुष्पम्। उत्तमम्। सुन्दरी छुरिका, सुन्दरी छुरिका। स्थूलः बालकः, स्थूलः बालकः, स्थूला बालिका, स्थूलं भवनम्। उत्तमम्, उत्तमम्। स्थूलं लड्डुकम्, स्थूलं लड्डुकम्। अस्तु, उत्तमम्। अतः उन्नतः वृक्षः, उन्नता महिला, उन्नतं गृहम्। अस्तु, अवगतम्? अग्रे गच्छामः। अनन्तरं यदि संस्कृतं पठति तर्हि निश्चयेन करोना रोगः न आगच्छति। यदि मार्गे गच्छति तर्हि निश्चयेन करोना रोगः आगच्छति। अग्रे, यदि संस्कृतं पठति तर्हि निश्चयेन लाभः अस्ति। निश्चयेन लाभः अस्ति। यदि संस्कृतं पठति निश्चयेन बुद्धिकुशलता भवति। उत्तमम्, उत्तमम्। मेघः अस्ति, निश्चयेन वृष्टिः भवति। निश्चयेन वृष्टिः भवति। अत्र एषः आफ्रिका खण्डः खलु अथवा किल? समानमेव खलु किल इति। न,
एषः दक्षिण अमेरिका खण्डः। धेनुः गर्भवती खलु? धेनुः गर्भवती। इदानीं निश्चयेन भवती मम गृहम् आगच्छति वा? अहं बहुशः आगच्छामि। अहं बहुशः आगच्छामि। एप्रिल 14 बहुशः गृहबन्धनस्य समाप्तिः भवति। बहुशः डिसेम्बर 2021 मध्ये करोना समाप्तिः भवति। बहुशः सर्वे बहुशः संस्कृतपरीक्षां स्वीकुर्वन्ति। बहुशः गजः वृक्षं कर्तयितुं शक्नोति, अन्यप्राणी न शक्नोति। अहं लेखितुं शक्नोमि, अहं संस्कृतं पठितुं शक्नोमि, अहं वृक्षारोहणं कर्तुं शक्नोमि। शक्नोमि, शक्नोति। गुलिका ज्वरं नाशयितुं शक्नोति। सचिन तेंडुलकरस्य इदानीम् अपेक्षया विराट कोहली उन्नतः अस्ति। सचिन तेंडुलकर अपेक्षया विराट कोहली उन्नतः अस्ति। सः वामनः अस्ति, सः उन्नतः अस्ति। एतस्य अपेक्षया एषः उन्नतः। सरोवरस्य अपेक्षया समुद्रे अधिकं जलम् अस्ति। मम अपेक्षया संध्या भगिनी बहु उत्तमं पठति। मम अपेक्षया सर्वे बहु उत्तमं संस्कृतं पठन्ति। तादृशम् अपेक्षया। दुर्योधनस्य अपेक्षया अर्जुनः बहु वीरः अस्ति। उत्तमम् उत्तमम् उत्तमम्। अस्तु, अग्रे गच्छामः वा? इतः पूर्वं 12 दिनानां गृहबन्धनम् अभवत्। इतः परम् 8 दिनानां गृहबन्धनम् अस्ति। इतः परं सर्वे संस्कृतेन सम्भाषणं कुर्वन्ति। इतः पूर्वं संस्कृतं न जानामि, इतः परं संस्कृतं जानामि। 10 दिनशिबिरात् पूर्वं संस्कृतं न जानामि, 10 दिनशिबिरात् अनन्तरं संस्कृतं जानामि। इत्युक्ते इतः पूर्वम्, इतः परं, पूर्वम् अनन्तरम्। इतः परं बहुशः रोगवर्धनं न भवति। इतः पूर्वं रोगविषये जागरूकता न आसीत्। इतः पूर्वम् अखण्डभारतम् आसीत्। इतः परं केवलं भारतम् अस्ति। उत्तमम्। अन्य कोऽपि वदति वा? इतः पूर्वम्, इतः परम् वदति वा? अस्तु, अग्रे गच्छामः। इतः पूर्वं वयं मुख आच्छादनं not wearing. Okay. न स्थापयामः। ओके। इतः पूर्वं मुखाच्छादनं न स्थापयामः। इतः परं मुखाच्छादनं निश्चयेन स्थापयामः। निश्चयेन स्थापयामः। इतः पूर्वं आङ्ग्लभाषां पाठितवान्। इतः परं
किमपि न पाठयिष्यामि। अस्तु, संस्कृतं पाठयतु महोदय कृपया अस्माकं कृते। अहं जनानां स्वास्थ्यः दृष्ट्या न पाठयिष्यामि। अस्माकं स्वास्थ्यं सम्यक् एव भवति, भवान् पाठयति चेदपि। अस्तु, केऽपि संशयाः सन्ति वा? कथां प्रति गच्छामः वा? संशयाः सन्ति वा? न सन्ति वा? उत्तमम्, अत्युत्तमम्। अस्तु, भवती सम्यक् पाठयति। धन्यवादः। आम् आम्। इतः पूर्वम् अहं कृषय इतः what was that? परम्, इतः परम् अहं स्थूल। Is it correct? स्थूलः वा? आम् वा? भविष्यति वा? इतः पूर्वं कृशः अस्मि, इतः परं स्थूलः भविष्यामि वा? अस्तु, उत्तमम्। अस्तु, इतः परं बालिका अस्मि, इतः पूर्वं वृद्धा इतः पूर्वं बालिका अस्ति। इतः पूर्वं बालिका अस्मि, इतः परं महिला, प्रौढा, ज्येष्ठा अस्ति भवामि। उत्तमम्। अस्तु, इदानीं कथां प्रति गच्छामः वा? एकः साधुः अस्ति। एकः साधुः अस्ति। साधुः नदीतीरे अस्ति। साधुः नदीतीरे अस्ति। साधुः अस्ति। साधुः अथवा अस्तु पुरुषः इति चिन्तयतु। तस्य शिष्यः अपि अस्ति। साधोः शिष्यः अपि अस्ति। शिष्यः साधुः किं करोति? नद्यां गच्छति, स्नानं करोति, बहिः आगच्छति। तदा किम् अभवत्? सः दृष्टवान् एकः कृमिः अस्ति अथवा कीटकम् अस्ति, वृश्चिकः। तस्य नाम वृश्चिकः। दशति। एकः वृश्चिकः अस्ति। साधुः पश्यति, वृश्चिकः नद्यां पतति। साधुः चिन्तयति अहं तस्य रक्षणं करोमि इति। अतः साधुः किं करोति? वृश्चिकं बहिः आनेतुं प्रयत्नं करोति। तदा वृश्चिकः साधुं दशति। पुनः वृश्चिकः जले पतति। पुनः साधुः बहिः आनेतुं प्रयत्नं करोति, पुनः दशति। एतादृशं बहुवारं भवति। तदा शिष्यः दृष्टवान्। सः उक्तवान्, साधु किमर्थं? साधुः प्रति पृच्छति, किमर्थं भवान् पुनः पुनः आनयति? वृश्चिकः दशति किल, अतः किमर्थं पुनः पुनः आनयति इति। तदा साधुः वदति, दंशनं वृश्चिकस्य लक्षणं। तस्य लक्षणम् अथवा स्वभावः वृश्चिकः न त्यजति। अहं किमर्थं मम परोपकारस्वभावं त्यजामि इति। अवगतम्? अतः अन्यः कथा इत्युक्ते सः मम कृते सम्यक् न कृतवान्, अतः अहं किमपि न करोमि तस्य कृते इति मास्तु। सर्वेषां कृते वयं सर्वदा उपकारमेव कुर्मः। ते अपकारं कुर्वन्ति चेदपि वयं सर्वदा उपकारमेव कुर्मः। वा? अवगतं वा?
इदानीम् एकैकः प्रयत्नं करोति वा? एकः साधुः अस्ति। उत्तमं सत्यं महोदय। नदीतीरे अस्ति, सः शिष्येण सह नदीतीरे अस्ति। उत्तमम्। अनन्तरं स्नानार्थं करोति। साधुः नद्ये स्नानः करोति। नद्यां स्नानं करोति। सः नद्याम् एकं वृश्चिकं पश्यति। उत्तमं। गणेश भट्ट महोदय। वृश्चिकः उदकम् अस्ति। नदी वृश्चिकः नदी जलम् अस्ति। नद्यां पतति। नद्यां पतति। उत्तमं। सनन्दं महोदय। साधुः पुनः पुनः वृश्चिकाम् आनयितुं प्रयत्नं करोति। प्रथमं वृश्चिकः दशति किल? वृश्चिका दशति, किन्तु साधुस्वभाववशेन वृश्चिकम् आनीतुं प्रयत्नं करोति। उत्तमम्। उत्तमम्। इदानीं दीपा महोदय। दीपा महोदये। वदतु। गीता हनुमान् महोदय, भगवत् महोदय। साधुः पुनः पुनः वृश्चिकम् आनयति। वृश्चिकः पुनः पुनः दशति। वृश्चिकः पुनः पुनः दशति। उत्तमं। मेहा महोदय। I cannot. प्रयत्नं करोतु। शिष्यः पृच्छति किल? वदतु। शिष्यः पृच्छति किमर्थं पुनः पुनः आनयति? वृश्चिकः दशति किल? किमर्थं पुनः पुनः आनयति? वृश्चिकः स्वभाव न त्यजामि। वृश्चिकः स्वस्वभाव न त्याजामि। अहम् उपकारं करोमि। उत्तमम्। अहम् उपकारं करोमि। सः दशनं वृश्चिकस्य लक्षणम्। उत्तमं सावित्री महोदय। दंशनं वृश्चिकस्य लक्षणं। परोपकारं मम लक्षणं। मनुष्यस्य लक्षणम्। उत्तमं। तस्य स्वभावं सः न त्यजति। अहमेव मम स्वभावं न त्यजामि। अहमपि मम स्वभावं न त्यजामि। उत्तमम्। उपकारमेव कुर्मः। करोमि। उपकारमेव करोमि। बहु उत्तमम्। अवगतं किल? स्वगुणं न त्यजन्तु। सर्वे स्वगुणं न त्यजतु। भगिनी मम राशि वृश्चिक राशि। अपकारिणामपि उपकारः करोतु। उत्तमम्। अस्तु, अग्रे गच्छामः वा? अवगतं किल? अन्ते कथां स्वीकरोमि चेत् सर्वेषां कृते समयः न पर्याप्तं भवति इति मत्वा अद्य किञ्चित् पूर्वमेव कथां स्वीकृतवती। सम्यक् अस्ति महोदय। सम्यक्। अस्तु। बालकः पठति इव नटति परन्तु दूरवाणीं पश्यति। इव संध्या भगिनी इव अहं पीपीटी न दर्शयामि।
सत्यवती भगिनी इव अहं सुन्दरं न वदामि। सावित्री भगिनी इव अहं प्रथमवारमेव संस्कृतं वक्तुं न शक्नोमि। तादृश। भारतीयाः धेनुं माता इव पूजयन्ति। भारतीयाः धेनुं माता इव पूजयन्ति। कुबेरः 100 लड्डुकानि ददाति। कुबेरः 100 लड्डुकानि ददाति। गणेशस्य कृते गणेशः 100 लड्डुकानि खादति। अहं गणेश इव 100 लड्डुकानि खादितुं न शक्नोमि। अहं संध्या भगिनी इव पाठं न पाठयति। पाठयामि। उत्तमम्। अग्रिमं गच्छामि। कुम्भकर्ण इव अहं लड्डुं न खादामि। लड्डुकं न खादामि। लड्डुकानि न खादामि। पीटी उषा इव धावितं न शक्नोमि। उत्तमम् उत्तमं बहु उत्तमम्। अहं पीटी उषा इव धावितुं न शक्नोमि। बहु उत्तमम्। कुम्भकर्णः इव अहं खादामि शयनमपि करोमि। अस्तु उत्तमं महोदय। अस्तु इतोपि इतोपि संध्या भगिनी जलम् आवश्यकं वा? संध्या भगिनी जलम् आवश्यकं वा? भवती म्यूट् मध्ये अस्ति वा? इतोपि न आवश्यकम्। इतोपि न आवश्यकम्। इतोपि आवश्यकं वा? न आवश्यकं। पर्याप्तम्। इतोपि इतोपि स्थलं नास्ति। इतोपि स्थलं नास्ति। कमलम् इत्युक्ते पद्मम्। कमलम् इत्युक्ते पद्मम्। पुष्पम् इत्युक्ते एतद्। पुष्पम् इत्युक्ते एतद्। शुनकः इत्युक्ते कुक्कुरः। शुनकः इत्युक्ते कुक्कुरः। इत्युक्ते इति। अस्तु दूरवाणी जङ्गमदूरवाणी इत्युक्ते एषा एषा किम् एषा क्षम्यताम् एषा का एषा जङ्गमदूरवाणी। जङ्गमदूरवाणी इत्युक्ते किम्? एषा जङ्गमदूरवाणी इत्युक्ते अग्नि इत्युक्ते वह्नि इति। उत्तमम्। अग्निः इत्युक्ते वह्निः। जलम् इत्युक्ते वारि। वारि। उत्तमम्। वृक्षम् इत्युक्ते पादपम्। वृक्षः इत्युक्ते पादपः। न न न न वृक्षः इत्युक्ते पादपः न। वृक्षः उन्नतः, पादपः वामनः। इदानीमेव आगच्छति तत् पादपं। वृक्षः इत्युक्ते बहुकालात् अस्ति तद् वृक्षः। अवगतम्? अस्तु अग्रिमम्। अन्तर्जालवेगः अधिकः चेत् कक्षा सम्यक् भवति। अन्तर्जालवेगः अधिकः चेत् कक्षा सम्यक् भवति। स्वच्छता अस्ति चेत् कोरोना रोगः न प्रसरति। नो चेत् शीघ्रं प्रसरति। चेत् नो चेत्। अहं पाकं करोमि चेत् खादामि, नो चेत् उपवासं करोमि।
अस्तु एतादृशं कोऽपि वदति वा? चेत् नो चेत् अहं संस्कृतं जानामि चेत् 10 दिनशिबिरं न गच्छामि, नो चेत् आगच्छामि। अहं ज्ञास्यामि चेत् न पठामि, नो चेत् पठामि। विद्युच्छक्ति अस्ति चेत् पाठः अन्तर्जालपाठः भवति, न चेत् पाठः न भवति। उत्तमम्। वृष्टिः अस्ति चेत् शालां न गच्छामि इति वक्तुम् अद्य अहं न शक्नोमि। तस्मादेव विद्युच्छक्ति। बुभुक्षा अस्ति चेत् खादामि, नो चेत् न खादामि। उत्तमं। गीता महोदये वदतु। पिपासा अस्ति चेत् जलं पिबामि, नो चेत् न पिबामि। उत्तमम् उत्तमम्। अवगतं किल? चेत् नो चेत्। वृष्टिः अस्ति चेत् सस्यानि वर्धन्ति, नो चेत् न वर्धन्ति। उत्तमम्। अनन्तरं कोऽपि? अस्तु, अग्रे गच्छामः वा? भोजने रक्तमरीचिका अस्ति चेत् अहं न खादामि। नो चेत् खादामि। नो चेत् खादामि। पत्नी गृहे अस्ति चेत् बुद्धिमान् भवामि। अस्तु, उत्तमम्। नो चेत् तत्तु नो महोदय चेत् सानन्दः इव क्रीडामि। कोलाहलं करोति वा? दत्तु महोदय कक्षायाम् अस्ति चेत् वाट् इस् इण्ट्रेस्टिङ्ग्? रुचिकरं भवति अथवा कक्षा रुचिकरं भवति। रुचिकरं न, अत्र रुचि किं वर्धयति, रुचिं वर्धयति। उत्तमम्। अग्रे गच्छामः वा? अस्तु। मम मित्रस्य विवाहः अस्ति, अवश्यं गन्तव्यम्। श्वः हनुमज्जयन्ती अस्ति, आञ्जनेयस्य पूजा करणीया। अत्र गन्तव्यं यथा अस्ति त्रिषु लिङ्गेषु भवति। गन्तव्यं, गन्तव्यः, कार्यालयः गन्तव्यः, देवालयः गन्तव्यः, गन्तव्या, शाला गन्तव्या, पाकशाला गन्तव्या, पाकशाला गन्तव्या, पाठशाला गन्तव्या, तादृशं। गन्तव्यं, पुस्तकालयं, पुस्तकालयं नास्ति, गन्तव्यम् इति आपणः गन्तव्यः एव। अस्तु, अवश्यं गन्तव्यं, तादृशं। पूजा करणीया। पुत्र्याः शिक्षणम् अभवत्, विवाहः करणीयः। स्नानं करणीयं, योगासनं करणीयं, मासपत्रिका पठनीया,
विषयाः ज्ञातव्याः विषयाः ज्ञातव्याः अत्र यस्मिन् लिङ्गे भवति पूर्वं पदं यस्मिन् लिङ्गं विभक्ति वचनं यस्मिन् लिङ्गं यस्मिन् लिङ्ग विभक्ति वचने भवति तस्मिन् लिङ्ग विभक्ति वचने एव एतदपि भवति पठनीया पठनीयः पठनीया पठनीयं ज्ञातव्यः ज्ञातव्या ज्ञातव्यं तादृशं करणीयः करणीया करणीयं संस्कृतभाषा ज्ञातव्या चेत् सम्भाषणं करणीयं पिपासा निवारणार्थं जलं पातव्यं धर्मकाले पयोहिमं खादनीयं घर्मकाले नास्ति क्षम्यतां घर्मकाले पयोहिमम् अथवा ग्रीष्मकाले पयोहिमं खादनीयं 15 दिनाङ्के बहिः गन्तव्यम् भगिनी अस्ति वा PDF अस्ति वा एकवारम् उद्घाटयति वा लोकहितं मम करणीयम् मनसा सततं स्मरणीयं सर्वं तादृशमेव भवति मनसा सतत धन्यवादः दत्तु महोदय मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं ध्यानेन पश्यन्तु सर्वे अत्र न भोगभवने रमणीयं न च सुखशयने शयनीयम् अहर्निशं जागरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं न जातु दुःखं गणनीयं न च निजसौख्यं मननीयं कार्यक्षेत्रे त्वरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं दुःखसागरे तरणीयं कष्टपर्वते चरणीयं विपत्तिविपिने भ्रमणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं गहनारण्ये घनान्धकारे बन्धुजनाये स्थिता गह्वरे तत्र मया सञ्चरणीयं लोकहितं मम करणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयम् संध्या भगिनी एकवारं स्क्रीन् PDF शेर् करोति वा टेबल प्रति गच्छति वा अत्र सर्वे पश्यन्तु वयं सर्वे एतत् सर्वं पठितवन्तः वदति वर्तमानकालः वदिष्यति भविष्यत्कालः वदतु आज्ञा प्रार्थना उक्तवान् उक्तवती भूतकाले उक्त्वा त्वा प्रत्ययः वक्तुं तुमन् एतादृशं बहूनि क्रियापदानि सन्ति कृपया सर्वे यदा समयः भवति तदा कृपया सर्वे पठन्तु एकवारम् अधः आगच्छतु भगिनी इतोपि अधः पश्यन्तु सर्वे कति क्रियापदानि सन्ति इति अभवत् कति क्रियापदानि सन्ति उपरि गच्छतु कति क्रियापदानि सन्ति कोऽपि वदति वा किं षष्टिः षट्षष्टिः षट्षष्टिः उत्तमम्
उत्तमं। षष्टि। सन्ध्या भगिनी एकवारं संख्याः पाठयति वा? संख्यापाठनं करोति वा? आं भगिनि। एकं भवति पुनः द्वे द्वे त्रीणि त्रीणि चत्वारि चत्वारि पञ्च पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश एकादश एकादश द्वादश द्वादश त्रयोदश त्रयोदश चतुर्दश चतुर्दश पञ्चदश पञ्चदश षोडश षोडश सप्तदश सप्तदश अष्टादश अष्टादश नवदश नवदश विंशतिः विंशतिः एकविंशतिः एकविंशतिः द्वाविंशतिः द्वाविंशतिः त्रयोविंशतिः त्रयोविंशतिः चतुर्विंशतिः चतुर्विंशतिः पञ्चविंशतिः पञ्चविंशतिः षड्विंशतिः षड्विंशतिः सप्तविंशतिः सप्तविंशतिः अष्टाविंशतिः अष्टाविंशतिः नवविंशतिः नवविंशतिः त्रिंशत् त्रिंशत् एकत्रिंशत् एकत्रिंशत् द्वात्रिंशत् द्वात्रिंशत् त्रयस्त्रिंशत् त्रयस्त्रिंशत् चतुस्त्रिंशत् चतुस्त्रिंशत् पञ्चत्रिंशत् पञ्चत्रिंशत् षट्त्रिंशत् षट्त्रिंशत् सप्तत्रिंशत् सप्तत्रिंशत् अष्टात्रिंशत् अष्टात्रिंशत् नवत्रिंशत् नवत्रिंशत् चत्वारिंशत् चत्वारिंशत् एकचत्वारिंशत् एकचत्वारिंशत् द्विचत्वारिंशत् द्विचत्वारिंशत् त्रिचत्वारिंशत् त्रिचत्वारिंशत् चतुश्चत्वारिंशत् चतुश्चत्वारिंशत् पञ्चचत्वारिंशत् पञ्चचत्वारिंशत् षट्चत्वारिंशत् षट्चत्वारिंशत् सप्तचत्वारिंशत् सप्तचत्वारिंशत् अष्टचत्वारिंशत् अष्टचत्वारिंशत् नवचत्वारिंशत् नवचत्वारिंशत् पञ्चाशत् पञ्चाशत्। अस्तु, पर्याप्तम्। एतत् केऽपि संशयाः सन्ति वा? नास्ति वा? अस्तु, अस्माकं समारोप कार्यक्रमः अस्मिन् शनिवासरे भविष्यति। समयः कः इति अहं वदिष्यामि, किन्तु सर्वेपि एकैकं श्लोकं वा भवतु, किञ्चित् संस्कृते कथां वा भवतु, किमपि एकैकं स्वीकृत्य कृपया वदन्तु। अहं कथां वदामि। कथा, प्रहेलिका अथवा हास्यकणिका, चाटुश्लोकः, सुभाषितं, श्लोकं, तात्पर्यं किमपि स्वीकुर्वन्तु। कृपया सर्वे अपि अग्रिमकक्षायां वयं पृच्छामः, आवां पृच्छावः। कृपया तस्मिन् समये के किं किं वदन्ति इति वदति चेत् अस्माकम् आवलिः भवति। यदा कार्यक्रमः भवति तदा आवल्यानुसारं वयं भवन्तः नामानि आह्वयामः। समयः कदा भगिनि? समयः कदा इति एकवारम् अहं दृष्ट्वा वदामि। यतोहि तस्मिन् समये किं न्यायनिर्णेताः इति नास्ति, यतोहि अङ्कान् न ददाति, अतः चिन्ता एव मास्तु। केवलं मुख्यातिथिः भवति, मुख्यातिथेः समयानुगुणं तद्भवति। प्रायशः प्रातः एव भवति, 9 वादने 10 वादने तादृशम् अहं सूचयिष्यामि। कृपया सर्वे अपि के किं किं वदन्ति इति कृपया दृढीकुर्वन्तु। वयं नामानि स्वीकुर्मः। भगिनी कृपया एकं चाकलेखं ददातु। अस्तु, निश्चयेन ददामि। भगिनी दिनाङ्कः कदा भवति?
शनिवासरः भगिनि। शनिवासरः दिनाङ्कः किम् अस्ति? अद्य 3rd शनिवासर 5 दिनाङ्के 4th सेप्टेम्बर् 4 दिनाङ्के। अस्तु भगिनि। हरि भगिनि लहरी कक्षा विषये सूचयति वा इदानीं? श्वः इदानीं समयः अस्ति। अस्तु, एतदनन्तरं यः कोऽपि अनुवर्तनम् इच्छन्ति चेत्, अनुवर्तनम् इत्युक्ते इदानीं किञ्चित् जानीमः, 10 दिनाभ्यन्तरे किञ्चित् अग्रे गन्तुम् इच्छन्तः सन्ति केचन इत्युक्ते तेषां कृते लहरी इति एकम् अस्ति। तत्र वयम् अत्र केवलं कानिचन विभक्तयः काश्चन विभक्तयः पठितवन्तः। किञ्चित् अग्रे द्विवचनं एकवचनं द्विवचनं बहुवचनं कथं भवति एतादृशं किञ्चित् अधिकं ज्ञास्यामः। यथा अस्माकं प्रवेश परिचय शिक्षा कोविदा इति करस्पाण्डेन्स् कोर्स् अस्ति। इत्युक्ते गृहे एव पठित्वा लेखितुं शक्नुमः। नास्ति चेत् एतादृशमेव कक्षाः अपि भवन्ति, निःशुल्केन एव भवन्ति सर्वे अपि। यः कोऽपि इच्छति चेत् अग्रे लहरी कक्षायां गन्तुम् इच्छति चेदपि सूच्यतां कृपया। आवश्यकं भगिनि। वयं नामानि स्वीकुर्मः। लहरी कक्षा अहम् एव पाठयामि इति न, अन्य कोऽपि पाठयति। अतः कृपया तेषां समयानुगुणेन भवति। भवन्तः समयः अनुकूलसमयः कः इति अपि पृच्छन्ति। अतः तत् तादृशकक्षा तु अग्रिम सप्ताहे वा अग्रिममासे वा एव भविष्यति। अतः कृपया यः कोऽपि इच्छन्ति चेत् नामानि दास्यन्तु कृपया। अस्माकं for how many days it will be and how much time we need to give? अस्तु, मासत्रयं भवति। मासत्रयं सप्ताहे द्विवारमेव भवति। एतादृशं प्रतिदिनं न आवश्यकं। सप्ताहे दिनद्वयं भवति। सप्ताहे दिनद्वयं सार्ध 1 घण्टा। Okay, weekly twice 1 hour for 3 months. सार्ध 1 घण्टा। एतादृशमेव। सार्ध 1 घण्टा। 1 घण्टा न, सार्ध 1 घण्टा। सार्ध 1 घण्टा तदेव। सार्ध 1 घण्टा भविष्यति। अतः सर्वे अपि चिन्तयन्तु, झटिति न आवश्यकं। गुरुवासर शुक्रवासाभ्यन्तरे नामानि कृपया ददातु। इतोपि भगिनी अभ्यासपुस्तकमपि अस्ति खलु? अस्तु, तत् अनन्तरं। कक्षा शनिवासरे भानुवासरे अस्ति वा? तदा यः आगच्छति सः पृच्छति सर्वेषां कृते किं समयं सम्यक् भासते इति। कः समयः सर्वे इच्छन्ति तादृशं पृच्छति। अस्तु, तदनुगुणमेव भवति कक्षा। अस्तु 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 तर्हि and for this enrollment we will get a form or anything in group or निश्चयेन भवति, निश्चयेन गूगल फॉर्म भवति। थैंक यू। अस्तु, समापयामः तर्हि। भगिनी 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 त्वम् एक गीतं गायति? एकं गीतं गायति त्वम्? एकः काकः भवती गातुम् इच्छति वा? नहीं, आप गाइए। इट वाज वेरी नाइस एंड स्वीट। एकः काकः शृगालः। एकः शृगालः, सॉरी, एकः शृगालः। अस्तु, अहं तादृशम् इतोपि एकं गीतम् अस्ति, अहं तत् श्वः गायामि।
वाट्सप् मध्ये प्रेषयतु भगिनि। भगिनी अहं वाट्सप् मध्ये प्रेषयतु। धन्यवादः। अहं रिकार्डिङ्ग् प्रेषयामि। कृत्वा प्रेषयतु। भगिनी अहं किञ्चित् वक्तुम् इच्छामि। सर्वेषां कृते नमस्कारः। सर्वे लहरी कक्षा पञ्जीकरणं कुर्वन्तु। I am also Lahari student. Lahari कक्षा अनन्तरं वक्तुं कथं वक्तव्यं, how to speak स्वल्पं ज्ञातवती। सर्वे लहरी कक्षा पञ्जीकरणं निश्चयेन कुर्वन्तु इति मम अपेक्षया। अस्तु भगिनि। अहं छात्रः भवितुं निश्चयेन करोमि। थैंक यू, धन्यवादः। निश्चयेन करोमि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादः। पुनः मिलामः। धन्यवादः।